श्रीशिवद्वादशनामस्तोत्रम्। प्रथमस्तु महादेवो, द्वितीयस्तु महेश्वरः, तृतीयो शङ्करो गेयस्, चतुर्थो वृषभध्वजः, पञ्चमं कृत्तिवासाश्च, षष्ठः कामाङ्गनाशनः, सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः, ईश्वरो नवमो गेयो, दशमः पार्वतीपतिः, रुद्र एकादश्चैव, द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः, स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः, मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो, द्वितीयस्तु महेश्वरः, तृतीयो शङ्करो गेयस्, चतुर्थो वृषभध्वजः, पञ्चमं कृत्तिवासाश्च, षष्ठः कामाङ्गनाशनः, सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः, ईश्वरो नवमो गेयो, दशमः पार्वतीपतिः, रुद्र एकादश्चैव, द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः, स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः, मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो, द्वितीयस्तु महेश्वरः, तृतीयो शङ्करो गेयस्, चतुर्थो वृषभध्वजः, पञ्चमं कृत्तिवासाश्च, षष्ठः कामाङ्गनाशनः, सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः, ईश्वरो नवमो गेयो, दशमः पार्वतीपतिः, रुद्र एकादश्चैव, द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः, स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः, मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो, द्वितीयस्तु महेश्वरः, तृतीयो शङ्करो गेयस्, चतुर्थो वृषभध्वजः, पञ्चमं कृत्तिवासाश्च, षष्ठः कामाङ्गनाशनः, सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः, ईश्वरो नवमो गेयो, दशमः पार्वतीपतिः, रुद्र एकादश्चैव, द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः, स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः, मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो, द्वितीयस्तु महेश्वरः, तृतीयो शङ्करो गेयस्, चतुर्थो वृषभध्वजः, पञ्चमं कृत्तिवासाश्च, षष्ठः कामाङ्गनाशनः, सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः, ईश्वरो नवमो गेयो, दशमः पार्वतीपतिः, रुद्र एकादश्चैव, द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः, स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः, मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो, द्वितीयस्तु महेश्वरः, तृतीयो शङ्करो गेयस्, चतुर्थो वृषभध्वजः, पञ्चमं कृत्तिवासाश्च, षष्ठः कामाङ्गनाशनः, सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः
ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव
सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः
सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति प्रथमस्तु महादेवो द्वितीयस्तु महेश्वरः तृतीयो शङ्करो गेयश्चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासाश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेश श्रीकण्ठश्चाष्टमस्मृतः ईश्वरो नवमो गेयो दशमः पार्वतीपतिः रुद्र एकादश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः कृतघ्नश्चैव घोनश्च ब्रह्मः गुरुतल्पगः स्त्रीबालघातुकश्चैव सुरापो वृषलीपतिः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति इति श्री शिवद्वादशनाम स्तोत्रम् श्री शिवार्पणमस्तु। ओम श्री सांब सदाशिवाय नमः।